अथ पंचमोऽध्यायः प्रथमः पादः। प्राक्रीताच्छः उगवादिभ्यो यत् कंबलाच्च संज्ञायां विभाषा हविरपूपादिभ्यः तस्मै हितं शरीरावयवाद्यत् खल यव माश तिल वृष ब्रह्मणश्च अजाविभ्यां थ्यन् आत्मन् विश्वजन भोगोत्तर पदात् खः सर्वपुरुषाभ्यां अणढञौ मानवचरकाभ्यां खञ् तदर्थं विकृतेः प्रकृतौ छदि रुपधि बलेर्ढञ् ऋषभोपान होर्यः चर्मणोञ् तदस्य तदस्मिन् स्यादिति परिखाया ढञ् प्राग्वतेष्ठञ् आर्हादगोपुच्छ संख्या परिमाणाट्ठ असमासे निष्कादिभ्यः शताच्च ठन् यता वशते संख्याया अतिशदन्तायाः कन् वतो ऋड्वा विंशति त्रिंशद्भ्यां ढुन्न संज्ञायां कंसाटिठन् शूर्पादयन्यतरस्यां शतमान विंशतिक सहस्र वसनादण अध्यर्ध पूर्व द्विगोर्लुग संज्ञायां विभाषा कार्षापण सहस्राभ्यां द्वित्रिपूर्वान् निष्कात् विस्ताच्च विंशतिकात् खः खार्या ईकन् पण पाद माश शताद्यत् शानाद्वा तेन कृतं तस्य निमित्तं संयोगोत्पातौ गोद्व्यचो संख्या परिमाणाश्वादेर्यत् पुत्राच्छ च सर्वभूमि पृथिवीभ्यामणयौ तस्येश्वरः तत्र विदित इति च लोक सर्वलोकाठ्ठञ् तस्य वापः पात्राष्ठन् तदस्मिन् वृद्ध्याय लाभ शुल्कोपदा दीयते पूरणार्धाठ्ठन् भागाद्यच्च तद्धरति वहत्या वहति भारात् वंशादिभ्यः वस्नद्रव्याभ्यां ठन्कनौ संभवत्यवहरति पचति आढकाचित पात्रात् खोन्यतरस्यां द्विगोष्ठंश्च कुलिजाल्लुक्खौ च सोऽस्यांश वस्नभृतयः तदस्य परिमाणं संख्यायाः संज्ञा संघ सूत्राध्ययनेषु पंक्ति विंशति त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टि सप्तत्यशीति नवतिशतं पञ्चदशतौ वर्गे वा सप्तनोञ् छन्दसि त्रिंशत् चत्वारिंशतोर्ब्राह्मणे संज्ञायां डण् तदर्हति छेदादिभ्यो नित्यं शीर्षच्छेदाद्यच्च दण्डादिभ्यो यत् छन्दसि च पात्राद्घंश्च कडङ्कर दक्षिणाच्छ च स्थाली बिलात् यज्ञत्विग्भ्यां घ खञौ पारायण तुरायण चान्द्रायणं वर्तयति संशयमापन्नः योजनं गच्छति पथ श्कन् पन्थोण नित्यम् उत्तरपथे नाहृतं च कालात् तेन निर्वृत्तं तमधीष्टो भृतो भूतो भावी मासाद्वयसि यत्खञौ द्विगोर्यप् षण्मासाण्यच्च अवयसि ठंश्च समायाः खः द्विगोर्वा रात्र्यः संवत्सराच्च वर्षाल्लुक्च चित्तवति नित्यं षष्टिकाः षष्टिरात्रेण पच्यन्ते वत्सरान्तात् छन्दसि संपरिपूर्वात् ख च तेन परिजय्य लभ्य कार्य सुकरम् तदस्य ब्रह्मचर्यं तस्य च दक्षिणा यज्ञाख्येभ्यः तत्र च दीयते कार्यं भववत् व्युष्टादिभ्योन् तेन यथा तथा च हस्ताभ्यां हणयतौ सम्पादिनि कर्मवेशाद्यत् तस्मै प्रभवति संतापादिभ्यः योगाद्यच्च कर्मण उकञ् समयस्तदस्य प्राप्तं ऋतोरण छन्दसि घस् कालाद्यत् प्रकृष्टे ठञ् प्रयोजनं विशाखाषाढादण मन्थदण्डयोः अनुप्रवचनादिभ्यश्च समापनात् सपूर्वपदात् ऐकागारिकट् चौरे आकालिकडाद्यन्तवचने तेन तुल्यं क्रिया चेद्वतिः तत्र तस्यैव तदर्हम् उपसर्गाच्छन्दसि धात्वर्थे तस्य भावस्त्वतलौ आचत्वात्
ननय पूर्वात् तत्पुरुषादचतुर संगत लवण वट युध कतरसलसेभ्यः पृथ्वादिभ्यः इमनिज्वा वर्णदृढादिभ्यः श्ञय च गुणवचन ब्राह्मणादिभ्यः कर्मणि च स्तेनात् यन्नलोपश्च सख्युर्यः कपिज्ञात्योर्ढक् पत्यंत पुरोहितादिभ्यो यक् प्राणभृज्जाति वयोवचनो गात्रादिभ्योञ हायनान्त युवादिभ्योण इगन्ताच्च लघुपूर्वात् योपधाद् गुरूपोत्तमाद् वुञ द्वन्द्व मनोज्ञादिभ्यश्च गोत्रचरणात् श्लाघात्याकार तदवेतेषु होत्राभ्यश्चः ब्रह्मणस्त्वः इति प्रथमः पादः। द्वितीयः पादः धान्यानां भवने क्षेत्रे खञ व्रीहि शाल्योर्ढक् यव यवक षष्टिकात् यत् विभाषा तिलमाशो मा भंगाणुभ्यः सर्वचर्मणः कृतः ख खञौ यथामुख सम्मुखस्य दर्शनः खः तत्सर्वादेः पथ्यंग कर्म पत्र पात्रं व्याप्नोति आप्रपदं प्राप्नोति अनुपद सर्वान्नायानयं बद्धा भक्षयति नेयेषु परोवर परंपर पुत्र पौत्र मनुभवति अवार पारात्यंतानुकामं गामी समां समां विजायते अद्यश्वीनापष्टब्धे आगवीनः अनुग्वलं गामी अध्वनो यत्खौ अभ्यमित्राच्छ च गोष्ठात् खञ भूतपूर्वे अश्वस्यैकाहगमः शालीन कौपीने अधृष्टा कार्ययोः व्रातेन जीवति साप्तपदीनं सख्यं हय्यंगवीनं संज्ञायाम् तस्य पाकमूले पील्वादि करणादिभ्यः कुणजाहचौ पक्षात्तिः तेन वित्तश्चुञचुक्चणपौ विनयभ्यां नानायौ न सह वेहे शालच्छं कटचौ संप्रोदश्च कटच्च अवात्कुटारच्च नते नासिकायाः संज्ञायां टीटय नाटज भ्रटचः नेर्बिडज बिरीसचौ इनच पिटच्चिकचिच उपाधिभ्यां क्यकन्ना सन्ना रूढयोः कर्मणि घटोठच् तदस्य संजातं तारकादिभ्य इतच् प्रमाणे द्वयसज् दघ्नय मात्रचः पुरुषहस्तिभ्यां मणच यत्तदेतेभ्यः परिमाणे वतुप् किमिदम्भ्यां वोघः किमः संख्या परिमाणे दति च संख्याया अवयवे तयप् द्वित्रिभ्यां तयस्या यज्वा उभादुदात्तो नित्यं तदस्मिन्नधिकमिति दशान्ताड्डः षदन्तविंशतेश्च संख्याया गुणस्य निमाने मयट् तस्य पूरणे डट् नान्ताद संख्यादेर्मट् थट् च छन्दसि षट् कति कतिपय चतुरां थुक् बहु पूग गण संघस्य तिथुक् वतोरिथुक् द्वेस्तीयः त्रेः संप्रसारणं च विंशत्यादिभ्यस्तमडन्यतरस्यां नित्यं शतादि मासार्ध मास संवत्सराच्च षष्ट्यादेश्चा संख्यादेः मतौच्छः सूक्त साम्नोः अध्यायानुवाकयोर्लुक् विमुक्तादिभ्योन् गोषदादिभ्यो वुन् तत्र कुशलः पथः आकर्षादिभ्यः कन् धनहिरण्यात् कामे स्वाङ्गेभ्यः प्रसिते उदराट्ठगाद्यूने सस्येन परिजातः अंशं हारी तंत्रादचिरापहृते ब्राह्मणकोष्णिके संज्ञायां शीतोष्णाभ्यां कारिणि अधिकम् अनुकाभिकाभिकः कमिता पार्श्वे नान्विच्छति अयः शूल दण्डाजिनाभ्यां ठक् ठञौ तावतिथं ग्रहणमिति लुग्वा स एषां ग्रामणीः शृङ्खलमस्य बन्धनं करभे उत्क उन्मनाः कालप्रयोजनात् रोगे तदस्मिन्नन्नं प्राये संज्ञायां कुलमाशादय श्रोत्रियश्छन्दोधीते श्राद्धमनेन भुक्तमिनिचनौ पूर्वादिनिः सपूर्वाच्च इष्टादिभ्यश्च छन्दसि परिपन्थि परिपरिणौ पर्यवस्थातरि अनुपद्यन्वेष्टा साक्षाद्द्रष्टरि संज्ञायां क्षेत्रियच् परक्षेत्रे चिकित्स्यः इन्द्रिय मिन्द्रलिंग मिन्द्रदृष्ट मिन्द्रस्विष्ट मिन्द्रजुष्ट मिन्द्रदत्तमिति वा
तदस्यास्त्यस्मिन्निति मतु रसादिभ्यश्च प्राणिस्थादातो लजन्यतरस्याम् सिद्धमादिभ्यश्च वत्सांसाभ्याम् कामबले फेनादिलच्च लोमादि वामादि पिच्छादिभ्यः शनेलचः प्रज्ञा श्रद्धार्चाभ्योणः तपः सहस्राभ्याम् विनीनी अण च सिकता शर्कराभ्याम् च देशे लुबिलचौ च दन्त उन्नत उरच् ऊष सुषि मुष्क मधोरः द्युद्रुभ्याम् मह केशात् वोन्यतरस्याम् गाण्ड्यजगात् संज्ञायाम् काण्डाण्डादीरन्नीरचौ रजः कृष्या सुति परिषदो वलच् दन्तशिखात् संज्ञायाम् ज्योत्स्ना तमिस्रा श्रृंगिणोर्जस्विन्नूर्जस्वल गोमिन् मलिन मलीमसाः अत इनिठनौ व्रीह्यादिभ्यश्च तुन्दादिभ्य इलच्च एक गोपूर्वाठ्ठय नित्यम् शतसहस्रान्ताच्च निष्कात् रूपादाहत प्रशंसयोर्यप् अस्माया मेधा स्रजो विनिः बहुलम् छन्दसि ऊर्णायायुस् वाचोऽग्मिनिः आलजाटचौ बहुभाषिणि स्वामिन्नैश्वर्ये अर्ष आदिभ्योच् द्वन्द्वोपतापगर्ह्यात् प्राणिस्थादिनिः वातातीसाराभ्याम् कुक्च वयसि पूरणात् सुखादिभ्यश्च धर्मशील वर्णान्ताच्च हस्ताज्जातौ वर्णात् ब्रह्मचारिणि पुष्करादिभ्यो देशे बलादिभ्यो मतुवन्यतरस्याम् संज्ञायाम् मन्माभ्याम् कंशम्भ्याम् बभयुस्तीतुतयसः तुन्दी बलिवटेर्भः अहम् शुभमोर्युस् इति द्वितीयः पादः। तृतीयः पादः प्राग्दिशो विभक्तिः किम् सर्वनाम बहुभ्यो द्व्यादिभ्यः इदम् इष् एते तौ प्रथोः एतदोन् सर्वस्य सोऽन्यतरस्याम् दि पञ्चम्यास्तसिल् तसेश्च पर्यभिभ्याम् च सप्तम्यास्त्रल् इदमोहः किमोत् वाह चच्छन्दसि इतराभ्योऽपि दृश्यन्ते सर्वैकान्य किम् यत्तदः कालेदा इदमोर्हिल् अधुना दानीम् च तदोदा च तयोर्दार्हिलौ चच्छन्दसि अनद्यतनेर्हिलन्यतरस्याम् सद्यः परुत्परार्यैषमः परेद्यव्यद्य पूर्वेद्यु रन्येद्यु रन्यतरेद्यु ऋतरेद्यु रपरेद्यु रथरेद्यु रुभयेद्यु रुक्तरेद्युः प्रकारवचने थाल् इदमस्थमुः किमश्च था हेतौ च छन्दसि दिक्शब्देभ्यः सप्तमी पंचमी प्रथमाभ्यो दिग्देश कालेष्वस्तातिः दक्षिणोत्तराभ्याम् मतसुच् विभाषा परावराभ्याम् अंचेर्लुक् उपर्युपरिष्टात् पश्चात् पश्च पश्चाच्च छन्दसि उत्तराधर दक्षिणादातिः एन वन्यतरस्याम दूरे पंचम्याः दक्षिणादाच् आहि च दूरे उत्तराच्च पूर्वाधरावराणामसि पुरधवश्चैषाम् अस्ताति च विभाषावरस्य संख्याया विधार्थे धा अधिकरण विचाले च एकाद्धो ध्यमुयन्यतरस्याम् द्वित्र्योश्च धमुय एधाच्च याप्ये पाशप् पूरणाद् भागे तीयादन् प्रागेकादशभ्योच्छन्दसि षष्ठाष्टमाभ्याम् य च मानपश्वङ्गयोः कन् लुकौ च एकादाकि निच्चासहाये भूतपूर्वे चरट् षष्ठ्या रूप्य च अतिशायने तमविष्ठनौ तिङश्च द्विवचन विभज्योपपदे तरबीयसुनौ अजादी गुणवचनादेव तुच्छन्दसि प्रशस्यस्य श्रः ज्य च वृद्धस्य च अन्तिकबाढयोर्नेदसाधौ युवाल्पयोः कनन्यतरस्याम् विन्मतोर्लुक् प्रशंसायाम् रूपप् ईषदसमाप्तौ कल्पब् देशीयरः विभाषा सुपो बहुच् पुरस्तात्तु प्रकारवचने जातीयर् प्रागिवात्कः अव्यय सर्वनाम्नामकच् प्राक्तेः कस्यचदः अज्ञाते कुत्सिते संज्ञायाम् कन् अनुकम्पायाम् नीतौ च तद्युक्तात् बह्वचो मनुष्य नाम्नष्ठज्वा घनिलचौ च प्राचामुपादे लडगुचौ च जातिनाम्नः कन् अजिनान्तस्योत्तरपदलोपश्च
ठाजादावूर्ध्वं द्वितीया दचः शेवल सुपरि विशाल वरुणार्यमादीनां तृतीयात् अल्पे ह्रस्वे संज्ञायां कन् कुटी शमी शुण्डाभ्योरः उत्वाडुपच् कासुगोणीभ्यां ष्टरच् वत्सोक्षाश्वर्ष भेभ्यश्च तनुत्वे किं यत्तदो निर्धारणे द्वयोरेकस्य डतरच् वा बहूनां जाति परिप्रश्ने डतमच् एकाच्च प्राचाम् अवक्षेपणे कन् इवे प्रतिकृतौ संज्ञायां च लुम् मनुष्ये जीविकार्थे चापण्ये देवपथादिभ्यश्च वस्तेर्ढञ् शिलायाढः शाखादिभ्यो यत् द्रव्यं च भव्ये कुशाग्राच्छः समासाच्च तद्विषयात् शर्करादिभ्योऽण् अंगुल्यादिभ्यष्ठ एकशालायाष्ठजन्यतरस्यां कर्कलोहितादीक प्रत्नपूर्व विश्वे मात्थाल् छन्दसि पूगान्यो ग्रामणी पूर्वात् व्रातच् फयो रस्त्रियाम् आयुधजीवि संघान्यट् वाह्यिकेष्व ब्राह्मण राजन्यात् वृकाट्येण्यन् दामन्यादि त्रिगर्त षष्ठाच्छः पर्श्वादि यौधेयादिभ्यामणयौ अभिजित् विदभृत् छालावत् शिखावत् क्षमीव दूर्णावत् छ्रुमदुणोऽञ् न्यादयस्तद्राजाः इति तृतीयः पादः। चतुर्थः पादः पादशतस्य संख्यादेर्वीप्सायां वुन् लोपश्च दण्ड व्यवसर्गयोश्च स्थूलादिभ्यः प्रकारवचने कन् अनत्यन्त गतौ तात् न सामि वचने बृहत्या आच्छादने अषडक्षा शितङ्ग्वलं कर्मालं पुरुषाद्युत्तर पदार्थः विभाषाञ्चेद दिक् स्त्रियाम् जात्यन्ताच्छ बन्धुनि स्थानान्ताद्विभाषा सस्थानेनेति चेत् किमेत्तिगव्यय घादाम्व द्रव्य प्रकर्षे अमुचत् छन्दसि अनुगादिनष्ठक् णचः स्त्रियामय अणिनुणः विसारिणो मत्स्ये संख्यायाः क्रियाभ्यवृत्तिगणने कृत्व सुच् द्वित्रिचतुर्भ्यः सुच् एकस्य सकृच्च विभाषा बहोर्धा विप्रकृष्ट काले तत्प्रकृतवचने मयट् समूहवच्च बहुषु अनन्तावसथेतिह भेषजान्यः देवतान्तात् तादर्थ्ये यत् पादार्घाभ्यां च अतिथेर्यः देवात्तल् अवेहिकः यावादिभ्यः कन् लोहितान्मणौ वर्णे चानित्ये रक्ते कालाच्च विनयादिभ्यष्ठक् वाचो व्याहृतार्थायां तद्युक्तात् कर्मणोण् ओषधेन जातौ प्रज्ञादिभ्यश्च मृदस्तिकन् सस्नौ प्रशंसायां वृगज्येष्ठाभ्यां तिल् तातिलौ च छन्दसि बह्वल् पार्थाच्छस्कारकादन्यतरस्यां संख्यैकवचनाच्च वीप्सायां प्रतियोगे पंचम्यास्तसिः अपादाने चाहीयरुहोः अतिग्रहाव्यथन क्षेपेष्वकर्तरि तृतीयायाः हीयमान पापयोगाच्च षष्ठ्या व्याश्रये रोगाच्चापनयने कृभ्वस्ति योगे संपद्यकर्तरि च्विः अरुर्मनश् चक्षुश्चेतो रहो रजसां लोपश्च विभाषा साति कार्त्स्न्ये अभिविधौ संपदा च तदधीनवचने देयेत्रा च देव मनुष्य पुरुष पुरु मर्त्येभ्यो द्वितीय सप्तम्यो बहुलम् अव्यक्तानुकरणात् द्व्यजवरार्धादनितौ डाच् क्रियो द्वितीय तृतीय शम्भ बीजात् कृशौ संख्यायाश्च गुणान्तायाः समयाच्च यापनायां सपत्र निष्पत्रादति व्यथने निष्कुलान् निष्कोषणे सुखप्रियादानुलोम्ये दुःखात् प्रातिलोम्ये शूलात् पाके सत्यादशपथे मद्रात् परिवापणे समासान्ताः न पूजनात् किमः क्षेपे नयस्तत्पुरुषात् पथो विभाषा बहुव्रीहौ संख्येये डज बहुगणात् ऋक्पूरब्धूः पथामानक्षे अच् प्रत्यन्वव पूर्वात् सामलोम्नः अक्ष्णो दर्शनात् अचतुर विचतुर सुचतुर स्त्री पुंसधेन्मन डुहर् सामवाङ्मन साक्षि ध्रुवदार गवोर्वष्ठीव पदष्ठीव नक्तम्
दिवरात्रिम दिवाहर्दिव सरजस निश्रेयस पुरुषायुष द्व्यायुष त्रायुषर्घ्य जुषजातोक्ष महोक्ष वृद्धोक्षो पशुनुगोष्ठश्वाहा ब्रह्महस्तिभ्याम वर्चसः अवसमन्धेभ्यस्तमसः श्वसो वसीयः श्रेयसः अन्ववतप्तात् रहसः प्रतेरुरसः सप्तमी स्थात् अनुगवमायामे द्विस्तावा त्रिस्तावा वेदिः उपसर्गादध्वनः तत्पुरुषस्याङ्गुलेः संख्याव्ययादेः अहः सर्वैकदेश संख्यात पुण्याच्च रात्रेः अहनोह एतेभ्यः न संख्यादेः समाहारे उत्तमैकाभ्यां च राजाः सखिभ्यश्टच् घोरतद्धितलुकि अग्राख्याया मुरसः अनोष्मायः सरसां जाति संज्ञयोः ग्रामकौटाभ्यां च तक्ष्णः अतेः शुनः उपमानादप्राणिषु उत्तर मृगपूर्वाच्च सक्थ्नः नावो द्विगोः अर्धाच्च खार्याः प्राचां द्वित्रिभ्या मञ्जलेः अनसन्तान्नपुंसकात् छन्दसि ब्रह्मणो जानपदाख्यायां कुमहद्भ्या मन्यतरस्यां द्वन्द्वाच्युदशहन्तात् समाहारे अव्ययी भावे शरत् प्रभृतिभ्यः अनश्च नपुंसकादन्यतरस्यां नदी पौर्णमास्याग्रहायणीभ्यः क्षयः गिरेश्च सेनकस्य बहुव्रीहौ सख्यक्ष्णोः स्वाङ्गात् षच् अंगुले दारुणि द्वित्रिभ्यां शमूर्ध्नः अप् पूरणी प्रमाण्योः अन्तर्बहिर्भ्यां च लोम्नः अयनासिकायाः संज्ञायां नसं चास्थूलात् उपसर्गाच्च सुप्रात सुष्व सुदिव शारिकुक्ष चतुरश्रैणी पदाजपद प्रोष्ठपदाः नयदुःसुभ्यो हलिसख्योरन्यतरस्यां नित्यमसिच् प्रजामेधयोः बहुप्रजाश्छन्दसि धर्मादनिच् केवलात् जम्भा सुहरित तृण सोमेभ्यः दक्षिणेर्मा लुब्धयोगे इच् कर्म व्यतिहारे द्विदण्ड्यादिभ्यश्च प्रसंभ्यां जानुनोर्जुः ऊर्ध्वाद्विभाषा ऊधसोनं धनुषश्च द्वासंज्ञायां जायायानिं गन्धस्य दुत्पूति सुरभिभ्यः अल्पाख्यायाम् उपमानाच्च पादस्य लोपो हस्त्यादिभ्यः कुंभपदीषु च संख्यासु पूर्वस्य वयसि दन्तस्य दत्रि छन्दसि च स्त्रियां संज्ञायां विभाषा श्यावारोकाभ्याम् अग्रांत शुद्ध शुभ्र वृष वराहेभ्यश्च ककुदस्यावस्थायां लोपः त्रिककुत् पर्वते उद्विभ्यां काकुदस्य पूर्णाद्विभाषा सुहृत् दुर्हृदौ मित्रामित्रयोः उरः प्रभृतिभ्यः कप् इनः स्त्रियां नद्यरितश्च शेषाद्विभाषा न संज्ञायाम् ईयसश्च वन्दिते भ्रातुः ऋतश्छन्दसि नाडी तन्त्र्योः स्वाङ्गे निष्प्रवाणिश्च इति 5मोऽध्यायः।